नमो नमः। सुप्रभातं। भवतां सर्वेषां स्वागतं। मङ्गलेन आरम्भः। अस्माकं पठनं पञ्चतन्त्रम्। ॐ ब्रह्मा रुद्रकुमार हरिवरुणयमाः वह्निरिन्द्रकुबेरः चन्द्रादित्यो सरस्वती उदधि युगनगाः वायुर्विभुजङ्गाः सिद्धानद्योऽश्विनो श्रीः दिद्धिरदितिसुताः मातरश्चण्डिकाद्याः वेदास्तीर्थानि यज्ञाः गणवसुमुनयः पान्तु नित्यं ग्रहाश्च मनवे वाचस्पतये शुक्राय पराशराय ससुताय चाणक्याय च विदुषे नमोऽस्तु नयशास्त्रकर्तृभ्यः। सकलार्थशास्त्रसारं जगति समालोक्य विष्णुशर्मेदं तन्त्रैः पञ्चभिरेतच्चकार सुमनोहरं शास्त्रम्। अनुवर्तयामः अस्माकं पठनं। गतवर्गेषु धनस्य आर्जनम् अतिमुख्यम् इति उक्तम्। इत्युक्ते प्राणान् त्यक्त्वा अपि रक्षणीयं धनं, तथा उक्तं। प्रयत्नः करणीयः धनार्जने, तेन जीवने साधनानि भवन्ति, सिद्धयः अपि सिद्ध्यन्ति इति उक्तं पूर्वम्। इदानीं किं वदति विष्णुशर्मा? किञ्चित् कालोपभोग्यानि धनानि, अशाश्वतं धनम् इत्यादि वचनानि वदति इदानीम्। इत्युक्ते यदि एतदेव पूर्वं वदति चेत् कोऽपि प्रयत्नः कोऽपि प्रयत्नं न करोति किल जीवने धनार्जने, पुनः कष्टे निमग्नाः भवन्ति। अतः पूर्वं तदुक्तं। तत् ज्ञानं प्राप्य अनन्तरम् एतत् ज्ञानम् आवश्यकं भवति। इत्युक्ते किञ्चित् कालभोगो उपभोग्यानि धनानि इति पुनः वदति। तदनन्तरं कथं धनस्य स्वभावः इति अपि किञ्चित् तत्र वदति। अस्माकं स्वभावः कथं, धनस्य स्वभावः कथं किञ्चित् वदति। अतः एव विवेकिनः जितात्मनः धनस्पृहां न कुर्वन्ति इत्यपि अत्र वदति एषः विष्णुशर्मा। नाम किमर्थं चेत् सुसञ्चितैः जीवनवत् सुरक्षितैः कथं निजे अपि देहे न वियोजितैः क्वचित् धनैः, एतत् सर्वं धनैः कथं भवति? धनानि इत्युक्ते सुरक्षितानि भवन्ति, पुनः सम्यक् सुसञ्चितानि भवन्ति धनानि। इत्युक्ते आर्जनेन सञ्चितं भवति, किञ्चित् किञ्चित् आर्जनं, तदनन्तरं सञ्चितं, चितं एवं राशि भवति। किञ्चित् किञ्चित् सुसञ्चितैः धनैः जीवनवत् वयं सुरक्षितं कुर्मः धनम्, अस्माकं प्राणवत् जीवनवत्। निजे देहे इत्युक्ते स्वस्मिन् देहे अपि कदाचित् न वयं व्ययं कुर्मः वियोजितैः। इत्युक्ते देहस्यापि इतोपि सुरक्षितं कुर्मः इति अर्थः अस्ति। कदाचित् देहे अपि वयं धनस्य व्ययं न कुर्मः, तत्रैव स्थापयामः धनम्। ओ धनम् अति मुख्यम् इति देहात् अपि। इत्युक्ते तावत् अस्माकं केर् भवति धनस्य पुंसां, परन्तु धनमपि तथैव अस्मान् केर् करोति वा इति प्रश्नः भवति। यदा पुंसः इत्युक्ते जीवः यमान्तं व्रजतः, यमान्तम् इत्युक्ते मृत्युकालपर्यन्तं गच्छति, तदा धनम् अतीव निष्ठुरम् इत्युक्ते निष्ठुरभावम्। इत्युक्ते एतावत् अत्र अत्र पश्यामः, भाष्ये पश्यामः, तेन सम्यक् भवतामपि अत्र निर्दया इति उक्तम्। अत्र दया भवति वा किञ्चित् अपि धनस्य इति प्रश्नः। इत्युक्ते we care about the money so much, but does the money care about us is the निष्ठुरैः धनैः नाम निर्दयैः धनैः। धनं निर्दयस्वभावं भवति धनस्य। एतैः धनैः
यदा मृत्युकालपर्यन्तं गच्छति जीवः, तदा पञ्चपदी न दीयते। इत्युक्ते पञ्च पदमपि अग्रे स्थापयित्वा अहो मम म मम जनः मृत्युमार्गं गच्छति, किञ्चिदपि अहं तस्य सुरक्षितं कथं करोमि वा अथवा चिन्तनं किं करोमि वा इति किमपि न इति अत्र उक्तम्। यद्यपि सुसञ्चितैः जीवनवत् सुरक्षितैः निजेऽपि देहे न वियोजितैः धनैः क्वचित्, इत्युक्ते देहात् अपि प्रियंवत् धनं यदा वयं कुर्मः तथा पालनं कुर्मः धनस्य, सञ्चितं कुर्मः धनस्य, तथापि जीवः पुंसः यमान्तं व्रजतोऽपि, इत्युक्ते मृत्युकालपर्यन्तं यदा गच्छति जीवः, तदा धनैः एतैः निष्ठुरैः पञ्चपदी न दीयते, धनैः पञ्चपदी अपि न दीयते इति दृष्टवन्तः वयं। पुनः न केवलं तत्, तदेकमस्ति, परन्तु यत्र धनम् अस्ति तत्र सर्वे जनाः कथं तत् जनसमीपम् आगत्य सर्वं धनं कथं हरति इत्यपि अत्र, इत्युक्ते किमपि वदन्ति, इदानीं धनमस्ति किल, व्ययं करोतु, एतत् कार्यं करोतु, एतत् करोतु इति एव उक्त्वा धनस्य पुनः हरणं भवति। अथवा धनस्य रक्षणं करोमि वा क्वचित् चिन्तयामश्चेत् रक्षणे को लाभः इत्यपि प्रश्नः भवति। एवं धनस्य यत्र यत्र कुत्रापि भवितुं नार्हति, स्थिरत्वं न भवति अपि अत्र उक्तम्। यथा आमिषं जले मत्स्यैः भक्ष्यते इति। आमिषम् इत्युक्ते तत् मत्स्याः किमपि तत्र मत्स्यग्राहकः किं करोति, किमपि आमिषं ददाति परन्तु प्रथमं, तदनन्तरं मत्स्यान् आहरति, जाले वा अथवा रज्ज्वा एवं करोति। बीट् इत्येव तत्। पुनः श्वापदैः अपि भुवि आकाशे पक्षिभिः, श्वापदैः इत्युक्ते क्रूरमृगैः वने किं कुर्वन्ति, यत्र कुत्रापि किञ्चित् मांसविषयं भवति, आमिषं भवति, तत् जले भवति चेत् मत्स्यैः भक्ष्यते, इत्युक्ते मीनैः भक्ष्यते। यदि भुवि भवति चेत् श्वापदैः भक्ष्यते, इत्युक्ते क्रूरमृगाः आगच्छन्ति, खादन्ति। आकाशे भवति चेत् पक्षिभिः भक्ष्यते, पक्षिभिश्चैव। तथा सर्वत्र वित्तवान्, धनं यस्य भवति तस्य जनस्य सर्वत्र एवमेव भवति। यत्र कुत्रापि गच्छतु सः, वित्तम् आहर्तुं सर्वत्र जनाः भवन्ति आहर्तुं। यथा आमिषम् आहर्तुं सर्वत्र भवन्ति, तथैव वित्तवान् आकर्षणीयः भवति। यथा जले यत्र मत्स्याः अपि आकर्षणं प्राप्य आमिषं खादन्ति मत्स्याः, तथैव क्रूरमृगाः अपि वने आमिषं दृष्ट्वा आकर्षणं प्राप्य तत्रापि खादन्ति। आकाशे अपि पक्षिभिः झटिति तत्र गच्छन्ति यत्र आमिषं भवति। तथैव धनवान् यत्र भवति तत्समीपे सर्वे अपि गच्छन्ति, यावत् शक्यं तावत् बहवः जनाः गच्छन्ति इति। यथा अत्र बहवः मत्स्याः गच्छन्ति, बहवः श्वापदाः गच्छन्ति, बहवः पक्षिणः गच्छन्ति, तथा। पुनः निर्दोषमपि वित्ताढ्यं, निर्दोषमपि वित्ताढ्यं। वित्ताढ्यः इत्युक्ते वित्तवान्, आढ्यः इत्युक्ते समृद्धः। अत्र वित्तसमृद्धः भवति। यमान्तं यमान्तिकं व्रजतः गच्छतः पञ्चपदानि अपि न गम्यते इति। आमिषं मांसं श्वापदैः सिंहव्याघ्रादिभिः क्रूरमृगैः। पश्यन्तु, वित्ताढ्यम् इत्युक्ते धनवान्, वित्ताढ्यः धनवान्, धनवन्तं। प्राप्तदोषः सदोषः अपि निर्दोषवत् एषः। निर्दोषमपि वित्ताढ्यं दोषवत्, एवं निरुपद्रवः
उपद्रवरहितः भवति इति भावः। उपद्रव इत्युक्ते क्रैसिस्। अर्थानां वित्तानां कष्टसंश्रयान् कष्टाश्रयभूतान् मूढः मूर्खः कष्टानि दुःखानि मोक्षं मोक्षं मुक्ति अग्रे एतानि पदानि अग्रे उपयोगं भवति भवताम्। आ, निर्दोषमपि वित्ताढ्यम् इत्युक्ते वित्तवन्तं धनवन्तं निर्दोषमपि दोषैः योज्यते नृपः। नृपः वा गवर्नमेण्ट् वा पेनाल्टीस् अधिकं भवति तेषां। तस्य समीपे धनमस्ति किल, हिल् पे द पेनाल्टी इति वत्। तत्रापि तथापि धनं गच्छति इति। निर्धनः तु प्राप्तदोषोऽपि सर्वत्र निरुपद्रवः भवति। So free from crisis bhavati esha. Prapta dosho api. Even though some mistakes happen, much penalties won't be given to that person. He cannot pay iti vat. Arthanam again. अत्र धनस्य कष्टानि अत्र वदति, परन्तु पञ्चपदी अपि नीयते न दीयते। अर्थानाम् इत्युक्ते धनानाम् अर्जने अतीव दुःखं भवति, दुःखेन अर्जनं भवति, कष्टेन भवति। अर्जितानामपि धनानां रक्षणे अपि कष्टं भवति, दुःखं। तथैव नाशे यदा यदा धननाशः भवति तदापि दुःखं भवति। व्यय अनन्तरमपि धनस्य धनस्य लुप्तम् इति कारणात् न्यूनम् इति कारणात् तत्रापि दुःखं भवति। एवं धिक् इति वदति इदानीं। धिक् धनम् इति वदति। धिक् अर्थान् धिक् धनानि। किमर्थं चेत् धनानि सर्वदा कष्टसंश्रयाणि। अर्थान् कष्टसंश्रयान् धिक् इति वदति। कष्टसंश्रयान् इत्युक्ते भवन्तः दृष्टवन्तः इत्युक्ते कष्टाश्रयभूतान् सर्वदा कष्टमेव परितः भवति धनानाम् इति। एवं नीतिशास्त्रं सर्वेषु कालेषु सर्वेषु स्थलेषु यत्र भवति शास्त्रं नाम तदेव किल। सर्वेषु कालेषु सर्वेषु स्थलेषु सर्वेषु अवस्थासु यत् सत्यं भवति तत् वचनमेव शास्त्रम् इति उच्यते। अतः नीतिशास्त्रं पञ्चतन्त्रे नीतिशास्त्रम् एतत् सर्वम् अस्मान् बोधयति अग्रे। इदानीम् अर्थार्थी इत्युक्ते धनार्थी यानि कष्टानि अयं मूर्खः सहते जनः कश्चित् यानि कष्टानि सहते अर्थार्थी धनार्थी शतांशेनापि तेषां कष्टानां 100th of it शतांशेन अपि यदि प्रयत्नं कुर्मः सहेम चेत् मोक्षार्थी तानि यदि सहते चेत् मोक्षार्थी तदा किं करोति मोक्षार्थी जेति मोक्षं प्राप्नोति इत्युक्ते तावन्ति कष्टानि भवन्ति इत्यर्थः। तेषां कष्टानां यत् अर्थार्थी मूढः यानि कष्टानि सहते तेषां कष्टानां शतांशेन अपि 100th of those मोक्षार्थी तानि कष्टानि यदि सहते चेत् मोक्षम् आप्नुयात्। तत्रापि इत्युक्ते कष्टसंश्रयं कथम् इति वदति। कथं कष्टसंश्रयम् इति वदति। मोक्षार्थी पुनः अपि कष्टं भवति एव अग्रे। अपरं विदेशवासजमपि इदानीं मन्तरः एतत् सर्वं हिरण्यकं वदति, भवन्तः जानन्ति किल। अपरं विदेशवासजमपि वैराग्यं त्वया न कार्यम् इति वदति। एतत् मित्रवत् वाक्यम् इत्युक्ते यथा विदेशवासम् इदानीं जातम् इति वैराग्यं त्वया न कार्यम् इत्युक्ते दुःखं न तथा कार्यम् इति। यतः विदेशम् अहम् आगतवान् तत्र कष्टानि भवन्ति इति न मन्तव्यम् इति। किमर्थं चेत्
कः धीरस्य मनस्विनः स्वविषयः को वा विदेशः स्मृतः यं देशं श्रयते तमेव कुरुते बाहुप्रतापार्जितम् इति। यत् दंष्ट्रानखलाङ्गुलप्रहरणैः सिंहः वनं गाहते तस्मिन्नेव हतद्विपेन्द्ररुधिरैः तृष्णां छिनत्ति आत्मनः इति वयं पश्यामः। तत्र पदानि अहं स्पष्टीकरोमि भवतां सहायार्थम्। विदेशवासजं परदेशनिवासजं दुःखं यत् भवति तत् न कार्यम् इति भवति। जम् इत्युक्ते जनितं, परदेशवासजनितं दुःखम् अथवा वैराग्यं न कर्तव्यम् इति। स्वविषयः इत्युक्ते स्वदेशः। बाहुप्रतापार्जितम् इत्युक्ते स्वबाहुबलार्जितम् इति अर्थः। बाहुप्रतापार्जितं स्वबाहुबलार्जितम्। पुनः दंष्ट्रानखलाङ्गुल, सिंहस्य दंष्ट्राणि भवन्ति, नखानि भवन्ति, लाङ्गुल भवति। प्रहरण, सिंह प्रहरति गजं वा अथवा यत्किमपि जन्तुं। नकादि आयुधजीवी इत्युक्ते दंष्ट्रनख इत्यादि आयुधानि एव भवति सिंहस्य। टैपो सम्यक् नास्ति। यद् वनं वा यद् धनं वा वनं गाहते आश्रयते, गाहते नाम आश्रयते, हतद्विपेन्द्ररुधिरैः, हतगजरुधिरैः। रुधिरं कीदृशं रुधिरं भवति इत्युक्ते गज हतेन रुधिरं भवति किल, तथा तथा तृष्णां पिपासां छिनत्ति, भिनत्ति इत्युक्ते तृप्तिं कारयति, पिपासां वा अथवा बुभुक्षां वा। इत्युक्ते न सीदति, पीडां न अनुभवति कदापि। इदानीम् अत्र पश्यन्तु। को धीरस्य मनस्विनः सविषयः स्वविषयः को वा विदेशः स्मृतः। धीरस्य मनस्विनः स्वदेशो वा परदेशो वा न स्मृतः भवति, पराक्रमः भवति। यथा भवतां सर्वेषां विदेशे आगत्य अपि पराक्रमाः भवन्तः सर्वे। तथैव यं देशं गच्छति तमेव कुरुते प्रयत्नात् जीवनं। बाहुप्रतापार्जितं यत् दंष्ट्रानख। हरि ओम महोदय, न श्रूयते। न श्रूयते वा? जयन्तिलाल महोदय, न श्रूयते वा? अधुना श्रूयते महोदय, मध्ये तु किञ्चित् दूरं गतम्। अस्तु, सम्यक् उक्तम्। इदानीं को धीरस्य एतत् पश्यामः। इत्युक्ते वयं सर्वे धीराः। इदानीं कः धीरस्य अस्माकं कः स्वदेशः इति कः परदेशः इति स्मृतः। यत्र धीराः भवन्ति तेषां तु यं देशं श्रयते तमेव कुरुते किल। किमर्थं चेत् तत्र पराक्रमिणः भवन्ति ते सर्वे। यत् दंष्ट्रानखलाङ्गुल इत्युक्ते यत् अस्माकं समीपं भवति, आयुधं वा अथवा रिसोर्सेस् वा भवति, इंटेलेक्ट् वा भवति, तेन तैः यद् दंष्ट्रानखलाङ्गुलप्रहरणैः सिंहः वनं गाहते, यत् वनं गाहते इति, यत् वनं गाहते तस्मिन्नेव वने हतद्विपेन्द्ररुधिरैः इत्युक्ते पराक्रमैः, रक्तैः, तादृश गजहतरक्तैः तृष्णां छिनत्ति आत्मनः। इत्युक्ते तृष्णाम् इत्युक्ते यत् वयम् इच्छामः तत् वयं प्राप्नुमः इति अर्थः। एवम् अत्र किमस्ति,
विदेशवासजं वैराग्यं त्वया न कार्यम् इति वदति। कः? मन्तरः, कूर्मः, हिरण्यकं वदति तत्। अस्तु, तर्हि अग्रे अर्थहीनः परे देशे गतः अपि यः प्रज्ञावान् भवति स कथञ्चिदपि न सीदति। इत्युक्ते न नाशं प्राप्नोति। किमर्थं न नाशं प्राप्नोति? अर्थहीनः परे देशे इत्युक्ते अपरस्मिन् प्रदेशे गच्छति चेत् गतोपि यः प्रज्ञावान् भवति। अत एव नीतिशास्त्रपठने अस्माकं लाभः कः इत्युक्ते एतदेव अस्ति, प्रज्ञावन्तः वयं भवामः इत्येव अस्ति अत्र। एतस्य विष्णुशर्मणः लक्ष्यमपि तदेव अस्ति। अस्माकं सर्वेषामपि यथा प्रज्ञावन्तः वयं सर्वे भवामः तथा एव करोति। तेन किं भवति? जीवने यत्र कुत्रापि गच्छामः अस्माकं कष्टानि न भवन्ति। इत्युक्ते परदेशे कष्टम् इति किमपि न भवति। अतः एव नीतिशास्त्रम् अतीव लाभदायकं भवति अस्य बहूनां जनानाम्। अत्र प्रज्ञाविषये बहुत्र वदति। सिंह शशक कथासु अपि तथैव वदति। इत्युक्ते प्रज्ञावान् कथं कष्टानि सहते इति वदति। एवं स कथञ्चिदपि न सीदति इति एव अस्ति अत्र। कथञ्चिदपि न कष्टम् अनुभवति, न कोलाप्स् भवति, न विनश्यति इति एव भवति। सर्वदा उत्थाय कार्यं करोति, प्रयत्नशीलः भवति इति एव अत्र सारांशः। पुनः एतत् सुभाषितं बहु सम्यक् अस्ति। एतत् कदाचित् भवन्तः अपि अनुवदन्तु। एतत् अनुवदन्ति चेत् सम्यक् भवति। एतत् प्रथममेकवारं वयम् अत्र पदानां ज्ञानं प्राप्नुमः। कः अतिभारः समर्थानाम्? अतिकष्टं किमपि न भवति। यः पराक्रमवान् भवति, समर्थः भवति, तस्य जनस्य अतिकष्टं किमपि न भवति। पुनः कष्टं व्यवसायिनाम् इत्युक्ते यः प्रयत्नशीलः भवति, कष्टप्रयत्नम् इत्यादि स्थलेषु कदापि दूरं तस्य जनस्य किमपि इत्युक्ते उद्यमं करोति। व्यवसायिनम् उद्यमशीलः भवति। यः उद्यमशीलः भवति तस्य अय्यो बहु दूरमस्ति, कथं गच्छामि इति न भवति। किमपि दूरं भवति चेत् अहम् उद्यमशीलः अहम्, अतः तत् प्राप्तुम् अहं शक्नोमि इति स्वभावः भवति तस्य। इत्युक्ते मोटिवेशनल् अस्ति। एतत् बहु मोटिवेशनल् अस्ति एतत् श्लोकः, एतत् वाक्यं। को विदेशः सुविद्यानां? विदेशः अपि किमपि न भवति। विद्या, यस्य विद्या भवति, सुष्ठु विद्यार्जनं यस्य भवति, भवतां सर्वेषामपि विद्यार्जितं यत् अस्माकं रिसोर्स् भवति, तत्र सुविद्यानां जनानां विदेशः किमपि न भवति। यत्र कुत्र भवतु स्वदेशवत् एव व्यवहरन्ति ते। किमर्थं चेत् तेषां समीपे विद्या अस्ति। पुनः यस्य समीपे प्रियवचनं भवति, तेषां प्रियवादिनां शत्रुः न भवति। कः शत्रुः भवति इति न, परः इति शत्रुः न भवति। अत्र पश्यन्तु कृपया। सुविद्यानाम् इत्युक्ते गृहीतविद्यानां, प्रियवादिनाम् इत्युक्ते मधुरवचन यः वदति सः मधुरवादिनां, परः इत्युक्ते शत्रुः न भवति। एवं अतिभारः इत्युक्ते अतिकष्टमिति किमपि न भवति तेषाम्। एवम् अस्मान् विष्णुशर्मा एवम् अस्मान् प्रेरयति सर्वदा। प्रज्ञावान् कथं जीवने एतादृश पराक्रमिणः कथं भवन्ति इति। तर्हि वयं कृपया भवन्तः अनुवदन्तु। कोऽतिभारः समर्थानां? कोऽतिभारः समर्थानां? किं दूरं व्यवसायिनां? किं किं दूरं दूरं व्यवसायिनां? व्यवसायिनां?
को विदेशः सुविद्यानां को को विदेशः विदेशस्य सुविद्यानां विद्यानां कः परः प्रियवादिनां कः परप्रियवादिनां परप्रियवादिनां पुनः वदामः कोऽति भारः समर्थानां कोऽति भारः भारः समर्थानां समर्थानां किं दूरं व्यवसायिनां किं किं दूरं दूरं व्यवसायिनां व्यवसायिनां को विदेशः सुविद्यानां को को विदेशः विदेशस्य सुविद्यानां विद्यानां कः परः प्रियवादिनां कः कः परः परप्रियवादिनां प्रियवादिनां एवं एवं अ, अ, एवं जोषयेत् इति तथा जोषयति मन्तरः हिरण्यकम् इत्युक्ते मित्रवत् मित्रवत् जोषयति एवं न कर्तव्यः इति इत्युक्ते विदेशवासजम् अपि वैराग्यं त्वया न कार्यम् इत्युक्त्वा एतत् सर्वम् उक्त्वा यथा धीरः भवति तथा वयम् इति उक्त्वा इदानीम् अग्रिमश्लोकं अपि सम्यक् अस्ति तत् प्रज्ञानिधिः भवान् सो दिस् इस् द पायिण्ट् again and again that Panchantram reiterates. Vishnu Sharma api etadeva bahutra vadati. Samanyah na. You are not ordinary, you're extraordinary, you're exceptional. That's all this Panchantram does to us. With all these stories it does. So basically this is the essence of Panchantram. But in various ways it drives this point. भवन्तः अपि इदानीं प्रज्ञानिधयः प्रज्ञानिधिः इति वदति एषः मन्तरकः वदति हिरण्यकं प्रज्ञानिधिः भवान् न प्राकृतपुरुषतुल्यः प्राकृतपुरुषः इत्युक्ते सामान्यजनः you're not any ordinary person so that is exactly what this does Panchatantra न प्राकृतपुरुषतुल्यः भवान् भवान् तु प्रज्ञानिधिः एव इति वदति इत्युक्ते जनः कोऽपि जनः भवति प्रज्ञानिधिः इति वदति प्राकृतजनः न इति एवम् उत्साहसम्पन्नम् अदीर्घसूत्रम् उत्साहसम्पन्नम् इत्युक्ते उद्यमशीलः यस्य भवति पराक्रमशीलः यस्य भवति प्रयत्नशीलः यस्य भवति उत्साहसम्पन्नः यः भवति अदीर्घसूत्रम् इत्युक्ते आलस्यं यस्य न भवति पोस्ट्पोन्मेण्ट् यस्य न भवति दीर्घसूत्रम् इत्युक्ते पोस्ट्पोनिङ्ग् अदीर्घसूत्रम् इस् नो पोस्ट्पोन्मेण्ट् नौ इस् द टैम् इति वत् so the one who acts like now is the time there are some people who are like when do we do this now like right now like that so those individuals adirgha sutram kriya vidignyam te yah janati ya janati katam kriya siddhi bhavati kriya vidhi jnanam bhavati ityukte kena prakarena kriya siddhi bhavati kena vidhina kriya siddhi bhavati iti kriya vidignyam व्यसनेषु असक्तम् इत्युक्ते कष्टेषु कदाचित् अपि असक्तः न भवति कष्टात् बहिः शीघ्रमेव आगच्छति पराक्रमात् व्यसनेषु असक्तः पुनः एतादृश मधुपानं द्यूतम् इत्यादि व्यसनेषु अपि न असक्तः भवति अतीव निद्रा तादृश व्यसनेषु असक्तः भवति चेत् कथम् उत्साहसम्पन्नः भवति न भवति किल अतः व्यसनेषु अपि असक्तं यः न सज्जते न सक्तः भवति सः तादृशजनः शूरः यः शूरः भवति यः कृतज्ञः भवति यः दृढसौहृदः भवति अत्र तादृशजनं स्वयमेव धनम् अन्वेषणं करोति मार्गति लक्ष्मीः स्वयमेव मार्गति किमर्थं चेत् तस्य समीपे एव जीवितुम् इच्छति इति अस्ति वासहेतुः वासकारणं धनस्य वासस्य अहं कुत्र निवसामि इति कारणं मार्गमाणा लक्ष्मीः अपि तत्र स्वयम् आगच्छति इति अस्ति अत्र पदानां वयं परिशीलनं कुर्मः पश्यन्तु प्रज्ञानिधिः प्रज्ञाधनः
प्रज्ञा एव निधिः यस्य सः प्राकृतपुरुषः साधारणजनः अदीर्घसूत्रं निरालस्यं क्रियाविधिज्ञं क्रियाकुशलं कौशल्यम् एक्स्पर्ट् क्रियाविधिज्ञः इस् एक्स्पर्ट् कार्यविध विधिज्ञम् इति भावः व्यसने विपत्तौ द्यूतादौ च असक्तम् अप्रवृत्तः भवति द्यूतादौ मधुपानस्य इत्यादि अतीव दृढसौहृदं दृढमित्रयुतम् इत्युक्ते दृढमित्रभावं यत्र यत्र भवति तत्र टीम् वर्क् इत्यादि भवति किल तादृशं तत्र निवासहेतोः मार्गति अन्वेषयति मार्गति लक्ष्मीः इति अस्ति तर्हि तदपि वयं अनुवदामि तदपि सम्यक् अस्ति किल उत्साह साहसम्पन्नमदीर्घसूत्रं क्रियाविधिज्ञं वसनेष्वसक्तं शूरं कृतज्ञं दृढसौहृदं च लक्ष्मीः स्वयं मार्गति वासहेतोः इतिवत् तर्हि अहं वदामि भवन्तः अनुवदन्तु उत्साहसम्पन्नमदीर्घसूत्रम् उत्साहसम्पन्नमदीर्घसूत्रं दीर्घसूत्रं क्रियाविधिज्ञं व्यसनेष्वसक्तं क्रियाविधिज्ञं क्रियाविधिज्ञं व्यसनेष्वसक्तं व्यसनेष्वसक्तं शूरं कृतज्ञं दृढसौहृदं च शूरं शूरं कृतज्ञं कृतज्ञं दृढसौहृदं दृढसौहृदं च लक्ष्मीः स्वयं मार्गति वासहेतोः लक्ष्मी लक्ष्मीः स्वयं स्वयं मार्गति मार्गतिवासहेतुः वासहेतोः एवम् एतदपि सुभाषितं महोदय तत्र हा, मार्गति इत्यस्य को अर्थः महोदय हा, हा, मार्गति इत्यस्य को अर्थः मार्गति तत्र इदानीं वयं चिन्तयतु अ, चिन्तयतु अ, वाल्मार्ट् इति कुत्र अस्ति इति वयं मार्गमाणः स्मः इति चिन्तयतु तत्र अन्वेषणं कुर्मः किल अन्वेषयति गतिः इति मार्ग इति पदं जानामि गतिः इति पदं जानामि किन्तु किन्तु मार्गति इति तु नूतनम् अस्ति मार्ग मार्ग एव अन्वेषणं अस्तु महोदय। मार्गति एव अन्वेषयति एव अस्तु इदानीं मार्गति मार्गामि मार्गति मार्गतः मार्गन्ति मार्गसि तत्वत् ओ अस्तु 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 एतत् क्रियापदं वत् अवगतं महोदय। एवमेव तत् यथा मार्गमाणः अस्मि इत्युक्ते अन्वेषणं कुर्वन् अस्मि इति अहं मार्गते मार्गमाण तदपि अस्ति अस्तु उत्तमप्रश्नः अपरं प्राप्तः अपि अर्थः इदानीं धनं प्राप्तं चेत् अपि कर्मप्राप्त्या पुनः नश्यति किल एतत् कार्यं कुर्मः इति भवति किल तत् सहजमेव एतत् पुनः वक्ष्यति एषः मन्त्रकः लक्ष्मीः स्वयं मार्गति वासयितुः तत् सत्यमेव धनम् आगच्छति एव परन्तु यथा पूर्वमुक्तं तत् अपरं प्राप्तः अपि अर्थः कर्मप्राप्त्या पुनः कार्यप्राप्तिकारणात् किं भवति पुनः धनं तत् यत् प्राप्यं तत् पुनः नश्यति तदेतावन्ति धनानि त्वदीयम् आसीत् मुहूर्तमपि अनात्मीयं भोक्तुं न लभ्यते यावन्ति धनानि अस्माकं भवति तावदेव भवति इति त्वदीयम् आसीत् तावदेव भवति मुहूर्तमपि अनात्मीयं भोक्तुं न लभ्यते इति यदस्मदीयं न हि तत् परेषाम् इति भवति किल पूर्वमपि उक्तं मुहूर्तमपि अनात्मीयं भोक्तुं न लभ्यते इति अस्ति एतदपि शास्त्रम् इत्युक्ते प्रयत्नम् अतीव करणीयं भवति तदनन्तरं धनस्य इत्युक्ते अशाश्वतरूपं जानीमः वयम् इति शास्त्रज्ञानम् अत्र यत् आत्मीयं न भवति भोक्तुं न भवति तत् भोक्तुं न लभ्यते यत् आत्मीयं न भवति तदपि शास्त्रमेव स्वयम् आगतमपि विधिना पुनः प्रह्रियते ह्रियते इत्युक्ते
हृतं भवति, धनं हृतं भवति, विधिना विधितता भवति, प्रोसेस्, द वर्ल्ड इज लाइक दैट, डिजाइन्ड लाइक दैट। एवं शास्त्रं तदेव अस्मान् बोधयति, इत्युक्ते कथम् अस्माकं जीवनं, कथम् एतत् सर्वम्। तर्हि एतदुक्त्वा पुनः सुभाषितम् अत्र वदति, इत्युक्ते सोमिलकः इति कश्चित् कथा, सोमिलकस्य कथा अस्ति, तत् अग्रे वयं पठामः। अर्थस्य उपार्जनं कृत्वा नैव भोगं समश्नुते, अरण्यं महत् प्राप्य, आसाद्य इत्युक्ते प्राप्य, मूढः सोमिलकः यथा। इदानीं सोमिलकस्य कथा अग्रे अस्ति, तदपि बहु सम्यक् अस्ति। इदानीं ये सः बहु कष्टेन अर्थस्य उपार्जनं करोति सोमिलकः, परन्तु किमर्थं तत् सर्वं भोगं न कर्तुं शक्नोति एषः, इत्युक्ते तत्र शास्त्रम् अस्ति, मुहूर्तमपि अनात्मीयं भोक्तुं न लभ्यते इति तत्र उत्तरम् अस्ति। कश्चिदपि जनः अहम् एतावत् धनं सम्पादितवान्, इदानीं सम्पादनानन्तरम् एतत् सर्वं ज्ञानं मुख्यं भवति। पूर्वं सम्पादनात् पूर्वं कष्टं प्रयत्नं कर्तव्यम् इति पूर्वम् उक्तम्। इदानीं प्राप्य धनं कीदृशं ज्ञानम् अस्माकं भवेत् इति अत्र उपदेशं करोति एषः विष्णुशर्मा। कथम् एतत् इति कथामाध्यमेन बोधयति अस्मान्। हिरण्यकाः इदानीं मन्त्रकः कूर्मः वदति एतत् सर्वम्, इदानीं हिरण्यकः शृणोति, कथम् एतत् इति पृच्छति हिरण्यकः। तर्हि कूर्मः मन्त्रकः इदानीं कथनस्य आरम्भं करोति। कस्मिंश्चित् अधिष्ठाने सोमिलकः नाम कौलिकः वसति। इदानीं तत्र पदानां ज्ञानम् अत्र भवतां सर्वेषाम् उपयोगः भवति। मन्दभाग्यसोमिलककथा इति आरभते अत्र। कौलिकः इत्युक्ते तन्तुवायः। तन्तुवायः भवन्तः जानन्ति? कोऽपि वदति तन्तुवायः? कोऽपि जानाति? अन्म्यूट् कृत्वा वदन्तु। न श्रुतं, न श्रुतं। न श्रुतं। So anyone? तन्तुवायः। तन्तुवायः तन्तवः इत्युक्ते थ्रेड्स्, तन्तूनां वस्त्रं निर्माति, तन्तुभ्यः वस्त्रं निर्माति। एवं वस्त्रे अपि तन्तवः भवन्ति किल। तन्तुवायः इत्युक्ते यः वस्त्रं निर्माय पुनः तत्र विविधवर्णलेपनं करोति किल, सः एव कौलिकः इति वदन्ति। पूर्वकाले अस्माकं देशे तस्मिन् स्थले यत्र कौलिकः भवति, तन्तुवायः भवति, तस्मिन् स्थले किं भवति, जनाः गत्वा श्वेतशाटिका भवति चेत् तद् दत्वा अत्र एतादृशवर्णलेपनं करोतु, एतादृशचित्रं तत्र स्थापयतु वस्त्रेषु इति गत्वा सः किं करोति, तादृश रङ्ग विरङ्ग तत् सर्वं तत्र रचयति। तस्मिन् पट्टरचना रञ्जितानि, पट्टरचना, पट्ट इत्युक्ते वस्त्रं, रचना रञ्जितानि इत्युक्ते कौशेयनिमित्तानि। अतीव सूक्ष्मतरं भवति, बहु कष्टं भवति तत् कार्यं सर्वं। प्रथमं तु उत्तमोत्तमतन्तूनां सङ्ग्रहणम् आवश्यकं, पुनः तस्मिन् चित्रितानि अपि भवन्ति। एवं कार्यं करोति सः। पार्थिवोचितानि इत्युक्ते राजयोग्यानि वस्त्राणि निर्माति। द डिज़ैन् अपि तथैव अतीव पार्थिवोचितानि करोति सः। उत्पादयति इत्युक्ते तादृश उत्पादनं सः कार्यं करोति, इत्युक्ते हि मेक्स् सच प्रोडक्ट्स्, रचयति अपि। एवमस्ति तस्य।
कस्मिंश्चित् अधिष्ठाने, अधिष्ठाने इत्युक्ते देशे, स्थले, नगरे इति। सोमिलकः नाम कौलिकः। इदानीं कौलिकः इत्युक्ते भवन्तः जानन्ति, वसति स्म। एतत् स्पष्टमस्ति किल, प्रथमवाक्यं। आम् कस्मिंश्चित् अधिष्ठाने सोमिलकः नाम कौलिकः वसति स्म। स च अनेकविधपट्टरचना रञ्जितानि वस्त्राणि पार्थिव उचितानि इत्युक्ते महार्हाणि, एक्स्पेन्सिव्, वेरि वेरि एक्स्पेन्सिव् क्लोत्, सदैव वस्त्राणि उत्पादयति। कीदृशवस्त्राणि उत्पादयति? अनेकविधपट्टरचना रञ्जितानि, ते विविध डिज़ैन्स्, कलर्स् अपि। रञ्जितानि नाम पेण्टिङ्ग्, तत्र कलर् एण्ड् आल्। रागः रञ्जितः, रागः इत्युक्ते कलर्, रञ्जितानि अपि कलर्फुल् इति एव अर्थः अस्ति। रचना इत्युक्ते डिज़ैन्। पार्थिवोचितानि इत्युक्ते है क्वालिटि इति अर्थः। जस्ट् महार्हाणि, पार्थिवोचितानि इत्युक्ते महार्घाणि, आल् दीस् वर्ड्स् आर् एक्स्पेन्सिव्, है क्वालिटि इति अर्थः। वस्त्राणि उत्पादयति, परं तस्य च अनेकविधपट्टरचना निपुणस्य अपि। सः कीदृशः निपुणः? एषः सोमिलकः कौलिकः अनेकविधपट्टरचननिपुणः एषः। इत्युक्ते is not limited in his knowledge of design and colorful things. He got expertise in it. So he got that. पट्टरचना निपुणस्य अपि, तस्य निपुणस्य अपि न भोजन आच्छादन, फूड एंड शेल्टर, भोजनाच्छादनाभ्यधिकं कथमपि अर्थमात्रं सम्पद्यते। यद्यपि तस्य निपुणस्य तादृश नैपुण्यमस्ति, तादृश कार्यं करोति, कष्टं करोति, तथापि कियत् धनमात्रं सम्पादयति, कियत् अर्थमात्रं सम्पद्यते चेत् सर्वदा भोजन आच्छादनात् अधिकं न किमपि भवति तस्य। इत्युक्ते अधिकं न सम्पद्यते इति। न भोजनाच्छादनाभ्यधिकं कथमपि अर्थमात्रं सम्पद्यते। Why is he limited to that much money is the wonder here. यद्यपि तस्य नैपुण्यमस्ति, यद्यपि तस्य परम अनेकविधपट्टरचना नैपुण्यमस्ति तस्य, तथापि अनेकविधपट्टरचना निपुणस्यापि भोजन आच्छादनाभ्यधिकं न कथम् अपि अर्थमात्रं सम्पद्यते इति अस्ति। तदेव आश्चर्यं कथायाम्। अथ अन्ये तत्र कौलिकाः भवन्ति किल, अन्ये कौलिकाः भवन्ति तत्र, सामान्यकौलिकाः ते सर्वे। ते किं कुर्वन्ति? सूक्ष्म डिज़ैन्, एतादृशं फैन् है क्वालिटी डिज़ैन् न कुर्वन्ति। ते स्थूलवस्त्रसम्पादनविज्ञानिनः एव। स्थूल is like ordinary, not like fine quality, like general. स्थूल वस्त्र संपादन विज्ञानिनः, परंतु ते महर्दि संपन्नाः। How come they are so rich? Mahardi, ardhi is like more and more, adhikam dhanam tatra. Katham iti ऐश्वर्ययुक्ताः, महर्दि संपन्नाः ऐश्वर्ययुक्ताः कथम् इति आश्चर्यम्। भोजन परिधानादि निर्वाह योग्यं यत् भवति तावदेव सम्पादयति, सर्वदा तावदेव भवति तस्य। सामान्यकौलिकाः, साधारण तन्तुवायाः
ते तु महर्दि सम्पन्नाः ऐश्वर्ययुक्ताः भवन्ति धनकनक समृद्धान् इत्युक्ते धनसुवर्णादिभिः सम्पन्नाः भवन्ति अधारणकम् अननुकूलं वास वासन वासान् अर्हम् इति भावः वास अनर्हं सो लेट् अस् रीड् दिस् इदानीं तत्र वाक्यस्य पश्यन्तु अन्ये तत्र सामान्यकौलिकाः स्थूलवस्त्रसम्पादनविज्ञानिनः इत्युक्ते एतावत् नैपुण्यमपि नास्ति तेषां तथापि ते महर्दिसम्पन्नाः इत्युक्ते ऐश्वर्ययुक्ताः सन्ति तान् अवलोक्य तान् दृष्ट्वा सः इत्युक्ते सोमिलकः कौलिकः स्वभार्याम् आहा स्वभार्यां वदति किं वदति प्रिये पश्य एतान् इति वदति प्रिये पश्य एतान् स्थूलपट्टकारकान् इत्युक्ते न अनेकविध पटरचना निपुण स्थूलपट्टकारकान् परन्तु धनकनक समृद्धान् धनसुवर्णादि बहु ते सञ्चिता भवन्ति तद् अधारणकम् अत्र पूर्वं भवन्तः दृष्टवन्तः इत्र अधारणकम् एतत् अननुकूलं वासा अनर्हम् इति भावः इत्युक्ते अत्र वासः सम्यक् नास्ति इति यत् आधारमस्ति अस्माकं तत् सम्यक् नास्ति इति स्थानम् अस्माकं मम स्थानम् इदानीं ऐ एम् स्टेइङ्ग् इन् अ राङ्ग् प्लेस् इति चिन्तयति ऐ एम् डूइङ्ग् द राङ्ग् थिङ्ग्स् इति चिन्तयति तदधारणकं मम एतत् स्थानं दट्स् वाट् इस् सेस् टु हिस् भार्याम् एतत् वदति स्वभार्याम् आहा प्रिये पश्य एतान् स्थूलपट्टकारकान् धनकनकसमृद्धान् तद् अधारणकं मम एतत् स्थानं ततः अहम् अन्यत्र उपार्जनाय गच्छामि इत्युक्ते doing the same thing again and again expecting the same result is not the wise thing, right? अतः सः किं करोति अन्यत्र उपार्जनाय गच्छामि इति वदति इदानीम् एतत् स्पष्टमस्ति लघु वाक्यमपि सरलम् अस्ति एतदेव प्रथमवारं यदा पञ्चतन्त्रं पश्यामः तदा भयङ्करमेव भवति एतत् वाक्यम् इदानीम् अत्र पश्यन्तु वाक्यं भयङ्करं भवति परन्तु अन्ततो गत्वा अति सरलं भवति संस्कृतम् अत्र एवमेव पश्य एतान् स्थूलपट्टकारकान् धनकनकसमृद्धान् अधारणकं मम एतत् स्थानं तत् इत्युक्ते तस्मात् कारणात् तत् पदस्य अपि ज्ञानं भवति अस्माकं तत् अन्यत्र उपार्जनाय गच्छामि सा प्राह इत्युक्ते भार्या सा प्राह वदति भ्रोः प्रियतमा मिथ्या प्रलपितम् मिथ्या प्रलपितम् एतत् यत् अन्यत्र गतानां धनं भवति इति मिथ्या एतत् सर्वम् इति वदति अन्यत्र गतानामेव धनं भवति स्वस्थाने न भवति धनम् इति मिथ्या प्रलपितम् इति वदति इत्युक्ते तावत् प्रयत्नं नावश्यकम् इति वदति सः तथा अवगच्छति एषः सौमलिकः उक्तं च उत्पतन्ति यदाकाशे निपतन्ति महीतले पक्षिणां तदपि प्राप्य न आदत्तम् उपतिष्ठति इति वदति न नादत्तम् उपतिष्ठति इति इत्युक्ते यत् आकाशं प्रति गच्छति तत् महीतलं पुनः आगन्तव्यमेव किल इत्युक्ते यत्र धनस्य उपरि गच्छति धनस्य व्ययमपि भवति पुनः तथा अत्रापि इतोपि स्पष्टं भवति भवतां सर्वेषाम् अत्र प्रलपितम् इत्युक्ते जल्पितं मिथ्या इति वदति महीतले भूतले पाताले वा पुनः आगच्छति
भाव्यं भवितव्यं करतलगतं हस्तगतं यत् भवितव्यं तत् अत्र एवं उत्पतन्ति यदाकाशे उत्पतन्ति यदि आकाशे मन्दभागे सुलिखितम् उत्पतन्ति यत् आकाशे इदानीम् अत्र उत्पतन्ति यदाकाशे निपतन्ति महीतले इति किल किमर्थं चेत् पक्षिणामपि तदपि प्राप्य आदत्तं न उपतिष्ठति इति वयम् इदानीं पश्यामः प्राप्त्या प्राप्त्या इत्युक्ते पूर्वजन्म प्राप्ति एव अत्र अर्थः अस्ति पूर्वजन्म प्राप्तं यत् भवति यत् आदत्तं भवति न दत्तं यदस्ति अदत्तं यत् अस्ति तत् न उपतिष्ठति इति भवति पूर्वजन्म प्राप्तिः यत् भवति तदेव उपतिष्ठति पूर्वजन्म प्राप्तं यत् न भवति तत् न उपतिष्ठति इति वदति अत्र न अदत्तम् उपतिष्ठति इत्युक्ते प्राप्त्या प्राप्त्या इत्युक्ते पूर्वजन्म प्राप्ति यत् भवति तदेव अत्र अर्थः अस्ति पुनः सा भार्या वदति न हि भवति यन्न भाव्यं भवति च भाव्यं विनापि यत्नेन यत् भाव्यं न हि भवति यन्न भाव्यं यत् न भवितव्यं भवति एतत् विदुरनीतिशास्त्रे अपि भवति तस्य धृतराष्ट्रस्यापि नीतिबोधः तत्रापि भवति एतत् सर्वं समानमस्ति एतत् विदुरनीति पठति चेदपि एतादृशानि एतादृशानि वाक्यानि तत्रापि दृश्यन्ते श्लोकाः अपि तत्र दृश्यन्ते न हि भवति यन्न भाव्यं भवति च भाव्यं यत् भवितव्यं तद् भवति एव इति वदति इत्युक्ते विधि तथा कारयति अस्माकं प्रयत्नं विनापि यत्नेन विधि तथा कारयति करतलगतमपि नश्यति इत्युक्ते अस्माकं हस्ते यत् आगच्छति ओहो अधिकं धनम् आगच्छति इति वयं पश्यामश्चेत् अपि परन्तु यस्य भवितव्यता नास्ति तस्य करतलगतमपि धनं पुनः नश्यति इति भार्या वदति अत्र इदानीम् एतादृशवाक्यं कथं शृणोति सोमिलकः चेत् यत् भवति तत् भवति यत् भवितव्यं तत् भवति चेत् तत्र प्रयत्नः न करणीयः तत् तादृशचिन्तनं सोमिलकः न तस्य श्रवणे तत् न सम्यक् भवति तस्य अतः पुनः तत्र उत्तरं वदति सः अग्रे तथा च इदानीं भार्या पुनः एकं सुभाषितं वदति आपत्काले तु सम्प्राप्ते यत् मित्रम् एतत् कथं आपत्काले तु सम्प्राप्ते यत् मित्रम् एतत् न भवितव्यम् एतत् there must be something wrong with the page numbers. See, yeah, that is correct. Sorry, this is 121, right? And this is 120. So yeah, something is wrong. This is where it should be. Yeah. Nahi bhavati yanna bhavyam bhavati cha bhavyam vinapi yatnena karatalagatamupi nashyati yasya tu bhavitavyata nasti. So after 131 there should be 132. So this is very important shloka here, and Viduraniti also says this shloka. This is a very, very amazing how the vidhi that Brahma and vidhi, how wonder it is what she says here. These are great shlokas, but then husband does not agree with it because he feels
This is how Vishnu Sharma puts the knowledge between us. Both husband and wife say good things, but they say the opposite things. It's like Nadi Tatam again, the flow of river and the flow of knowledge between the two banks. So that's what happens after we read this. So this is a very important shloka, the next one. So Vidhi, about the Vidhi she speaks here. Nahi bhavati yanna bhavyam, bhavati cha bhavyam vinapi prayatnena, because Vidhi balena Vidhi tata karayati iti. Karatala gatam api nashyati yasya tu bhavitavyata nasti iti asti. Puनः अत्र वदति भवन्तः अपि तत् अनुवदन्तु यथा धेनु सहस्रेषु वत्सः विन्दति मातरं यथा पुराकृतं कर्म कर्तारम् अनुगच्छति इति यथा धेनु सहस्रेषु वत्सः विन्दति मातरं धेनु सहस्राणि सहस्रधेनवः भवन्ति किल तत्र कथं वत्सः मातरं पश्यति इति आश्चर्यम् सहस्रधेनवः भवन्ति परन्तु वत्सः कथं मातरं विन्दति is finding. How does it find mother is a wonder in the universe. तथा एव पुराकृतं कर्म कर्तारम् अनुगच्छति. पुराकृतं कर्म कर्तारम् अनुगच्छति इति अस्ति. How did the work I did in 10 years ago, its results come now, is a wonder also, right? That these are the two wonders in the world. So this is the same thing that when thousands of cows come back after grazing, Gopala, when he brings back, it's always a wonder how there is no ambiguity for the child. It directly goes in a straight line to mother. It's not like there is searching or anything. That is always the wonder that our predecessors, our Purajas have seen it. So although it is thousands and thousands, so how it knows it is a wonder, and there is certain process in the universe like that. In the same way, purakrutam karma api kartaram anugacchati iti asti. Tari bhavantah api tat कृपया एतदपि अनुवदन्तु कृपया. यथा धेनुसहस्रेषु वत्सो विन्दति मातरं तथा पुराकृतं कर्म कर्तारम् अनुगच्छति. अत्र पुनः एषः वदति if we are sleeping, this purakrutam karma, where it is punyam or papam, whatever it is, that will follow us. Good or bad deeds, whatever we did, it will follow us. How? He says, if we are sleeping, it comes and sleeps with us. If you are walking, that comes and walks with us. Like this vatsa, like the vatsa comes, follows the mother. Like that only it will follow us. Naranam praktanam karma. Atmana sahabud. It always stays with us. Tishtet tu atmana saha. Shayanaha. If shayanaha chet, if a person is sleeping, tena saha. Shayanena saha shete. Sleeps along with the person. Gachantam anugacchati. Shete saha shayanena. Gachantam anugacchati. Naranam praktanam karma. Purakrutam karma. Praktanam karma is purakrutam karma. Tishtet tu ata sahatmana. Atmana saha bhavati sarvada. Punah atra udaharanamasi. Yatha chaya atapo nityam. Chaya and atapaha. So the light, the sunlight and the shadow. Chaya atapo
नित्यं सुसम्बद्धौ परस्परम् एवं कर्म च कर्ता च संश्लिष्टौ इतरेतरम्. So they both are intertwined. Samshlishta is they are intertwined. Both karma and karta, they are always intertwined. Iti. Chaya tapo yatha bhavati tata. They are always together. Iti. So atapaha dharmaha. Itaretanam parasparam samshishto samprukto bhavati. Iti. So we'll get to the next class. ओम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्. ओम शान्तिः शान्तिः शान्तिः. हरि ओम नमो नमः. धन्यवादः. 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 शुभदिनम्.